नमो नमः सुप्रभातः बेंगलुरुतः प्रणानन्दरथः एकं गीतं प्रस्तौति यत् डॉक्टर सिद्धर भास्कर वर्णेकर द्वारा लिखितम् अस्ति तत् लोकहितं मम करणीयम् अस्ति शृण्वन्तु मनसा सततं स्मरणीयं वचसा सततं वदनीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं न भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयं न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं कार्यक्षेत्रे तोरणीयं लोकहितं मम करणीयं दुःखसागरे तरणीयं कष्टपर्वते चरणीयं विपत्तिविपिने भ्रमणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं गहनरण्ये घनांधकारे बंधुजनाय स्थिता गौहरे तत्र मया संचरणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् अस्मिन् गीते सर्वप्रथमंगेव मनसा यत् कर्म अस्माकं करणीयमस्ति तस्य स्मरणं सर्वादौ एव करणीयं तदनन्तरम् एव वाक्येन वदनीयं लोकानां हितं एव अस्माकं व्रतं भवेत् इति कथनीयमस्ति अस्माभिः त्यागं परित्यज्य भोगं न तु आश्रयणीयम् सुखशयने न एव शयनीयम् अह च निश च सर्वदा एव अहर्निशं वयं सर्वे
जागृताः सन्तः जनानां हितं करणीयं, कदापि दुःखं न चिन्तनीयं, दुःखं परित्यज्य कर्म एव करणीयम्, आत्मनः सुखविषये चिन्ता न कार्या। हमेशा वयं सर्वदा एव कार्यक्षेत्रे तरणीयाः भवेम। दुःखं भवतु नाम समीपे महान् पर्वत तिष्ठतु अपि, तथापि विपत्तिविषये चिन्तां न कृत्वा सर्वाङ् बाधाङ् एव अतिक्रम्य जनानां हितं करणीयं। भवतु नाम गहनारण्यं, मार्गः भवतु नाम कष्टकरः, तथापि लक्ष्यं प्राप्तुं जनानां हितं साधयितुम् अग्रे गन्तव्यम्। अतीव समीचीनम् इदं गीतं, सर्वेषां कृते लोकहितं एव व्रतरूपेण आचरणीयं। धन्यवादाः, नमो नमः।